वहन्तु अस्मापदे गोमतीर्न उषासः वीरपदे सतमुच्छन्तु भद्राः कृतं दुहाना विस्पदप्रवीणाः यूयं वादस्वस्तिभिः सदा नः ॐ भद्रं कर्णे विशृणुयाम देवाः भद्रं वस्येमाक्षभद्रजद्राः त्रैरङ्गैः दुःप्रभागं स्वस्तनूभिः ऋषेम देवहितं निधायुः स्वस्ति न इन्द्रो वृद्धस्रवाः स्वस्ति न पूषा विश्ववेदाः स्वस्ति हस्ताक्षो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु ॐ शान्ति शान्ति शान्तिः ॐ लं नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं दत्तासि त्वमेव केवलं दत्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं कल्पितं ब्रह्मासि त्वं साक्षात् आत्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अवत्वं माम् अवभक्तारम् अवस्रोधारम् अवदाधारम् अवदाधारम् अवानूचानम् अवशिष्यम् अवपुरस्ताद् अवदक्षिणार्ताद् अवपश्चार्ताद् अवूहूदरार्ताद् अवचोर्ध्वार्ताद् अवादरार्ताद् सर्वतो